च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पथाय च दूरे पथाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेभ्याय च पूज्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाढ्याय च नमः षष्ट्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपद्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च